अपरम युद्धम न कांक्षामः वाशिंगटन। वयम अपरम युद्धम न कांक्षामः उद्विग्नतां च वर्धयितुमपि नेच्छामः। अमेरिका देशः भणति। जोर्डान नगरे ईरान देश प्रेरिताः आक्रमणकाराः अमेरिका देशस्य 3 योद्धान् अमारयन्। अमुं विषयम् अधिकृत्य अमेरिका देशः प्रतिक्रियाम् अदात्। वयं तत्प्रदेशस्य संरक्षणे बद्धाः एव। आक्रमणेन 63 अधिकाः अमेरिका देशस्य योद्धाः व्रणिताः। केषाञ्चन स्थितिः गभीरा वर्तते इति श्वेतभवनस्य राष्ट्रीय भद्रता परिषदः कार्यतन्त्र समन्वयकारः जान किर्बी पत्रकारान् उद्दिश्य अकथयत्। स्ववाचमनुवर्तयन् अस्माकं देशस्य सैनिकाः भयोत्पादनं सम्मुखीकर्तुं मित्रराष्ट्रैः सह कार्यकरणस्य लक्ष्यम् अवाप्नुवन्। अतः अस्य आक्रमणस्य अधिकं विवरणं संगृहीतम् अस्ति। कार्याचरणम् अनुवर्तते। भयोत्पादन विरोधी कार्यतन्त्रं प्रत्येकं विभिन्नं च इस्रेल देश प्रोत्साहनाय न इदम् आरब्धम्। अस्मिन् प्रदेशे व्यावक्ष धर्मम् अवरोधुं दीर्घकालात् प्रयत्नः प्रचलति। अध्यक्ष जो बाइडेनः राष्ट्रीय भद्रता दलं प्रति आगत्य परिशीलयति इति अकथयत्। श्रोतारः अग्रे चरामः। हनुमध्वज संघर्षः विपरिणमति। मण्ड्य केरुगोलु ग्रामे उड्डायितस्य हनुमध्वजस्य निष्कासनं विरुद्ध्य मण्ड्यनगरे प्रवर्तमाना प्रतिभटना द्वितीयदिने उन्नतस्तरं प्राप्नोत्। भारतीय जनता पक्ष जेडीएस नेतृत्वे सहस्राधिकाः रामभक्ताः केरुगोलु ग्रामतः मण्ड्य मण्डलाधिकारी कार्यालयपर्यन्तं 15 किलोमीटर बृहतीं पादयात्राम् अकुर्वन्। राज्य सर्वकारं विरुद्ध्य तीव्राक्रोशं प्राकटयन् पूर्वतन मुख्यमंत्री एच.डी. कुमारस्वामी, पूर्व सचिवो सी.टी. रवि, जनार्दन रेड्डीं संयोज्य नायकाः प्रतिभटनायां भागं स्वीकृत्य सर्वकारस्य प्रशासनं विरुद्ध्य तीव्राक्रोशं प्राकाशयत्। श्रोतारग्रे सरामः। माल्डीव्स अध्यक्षाय पदच्युतिभीतिः। नवदेहली। भारत विरोधी माल्डीव्स देशस्य अध्यक्षः मोहम्मद मुइज्जो सम्प्रति पदच्युतिभीतिम् अनुभवन् वर्तते। देशस्य संसदि बहुमतयुक्ताः माल्डीव्स डेमोक्रेटिक पक्षस्य सदस्याः अध्यक्षं विरुद्ध्य वाग्दण्डन विधेयकम् उपस्थापयितुम् अपेक्षितानि हस्ताङ्कनानि अलभन्त। सचिव नियुक्ति विषये कोलाहलस्य परे एव एतादृश घटना अघटिता। 34 सदस्याः वाग्दण्डन विधेयकपत्रे हस्ताङ्कनम् अकुर्वन्। वाग्दण्डने प्रवृत्ते अध्यक्षेण पदं त्यजनीयं भविष्यति। माल्डीव्स देशस्य विपक्षः भारतदेशस्य परतः सन्ति। परम् अध्यक्षः भारत विरोधी वर्तते। अतः समरः आरब्धः। भारत विरोधी नीत्यैव समस्ते देशे मुइज्जोः विरोधं सम्मुखे कुर्वन्तः। श्रोतारः अग्रे सरामः। इंडियाख्यः पक्षसमूहो नीतीशेन विराकृतः। बिहारे नूतनः सर्वकारः, नूतनो मुख्यमन्त्री स्वस्ति नीतीश कुमारः। मित्रपरिवर्तनं तस्यास्ति क्रीडनम् इव। इदानीं तेन भारतीय जनता पक्षो नूतनतया मित्ररूपेण स्वीकृतः। बिहारराज्ये राष्ट्रीय जनता दल भारतीय जनता पक्षो जेडीयू पक्षापेक्षया संख्यादृष्ट्या बलीयांशो, किन्तु बहुमतस्य अभावेन तौ दुर्बलीकृतौ। अपि च राजकीय लाभाय नीतीश विधेयो भवतः भविष्यतश्च बहुमत अलब्ध्वापि कियन्ति वर्षाणि नीतीशो मुख्यमन्त्रिपदम् अलङ्कृतवान् इति विलोक्य अस्माभिः उच्यते। परिस्थितया एव
तम अनुवग्नेन यारस्य त्रिषु पक्षेषु कथं तु नाम भगवत्तम चेत् बालोऽपि वदति राज्यान्तरेषु नमो न लभ्यते शासन बाबू इति सोऽस्ति प्रथितयसा स आसीत् इत्याख्य प्रतिपक्ष समूहस्य स्थापकेषु अन्यतमः मुख्यः स एव आसीत् आशा किरणः किन्तु बहुभिः कारणैः सोऽस्ति पृष्ठतः कृतः तस्य बलीयस्त्वं न्यूनयितुं प्रयत्नो विहितः इदानीं तस्याभावः प्रतिपक्षसमूहं नितरां बाधते प्रशान्तकिशोरमतानुसारेण नीति च उक्ते प्रतिपक्षसमूहे अभविष्यत् चेत् पञ्चेव लोकसभास्थानानि प्राप्स्यते तत्तेन संस्कृत अतो लाभगणितेन प्रेरितेन तेन मित्रपरिवर्तनं कृत उक्तं विपक्षसमूहम् अग्रे नेतुं कोऽपि विश्वासो नेता अद्यावधि न लभ्यते हस्तगतः कपोतः उदडीयतः इतो मयूरो दृश्यतां ततश्च सुतरग्रेसरा विरोधः सम्मुखीकृता युद्धे जनवरी मासस्य 12 दिनाङ्के सम्पन्ने बालरामस्य प्राणप्रतिष्ठापनकार्यक्रमे इमाम् आख्य मुसल्मान् सङ्घटनायाः मुख्यस्थः इमाम् रायवदः भागम् अवहत् सः तदनन्तरं स्वधर्मीयैः विरोधः सम्मुखीक्रियमाणोऽस्ति इति वार्ता पत्रिकायाः दृश्यावल्याम् अवदत् विवरण प्रदत्त प्राण प्रतिष्ठापन कार्यक्रमे प्रधानी नरेंद्र मोदी सकल विधीन निर्वहत् समये विविध समुदायानां विविध क्षेत्राणां च 7,000-अधिकाः जनाः आहूताः अवर्तन्त यदाहं रामजन्मभूमि विश्वस्त मण्डल्या आह्वानम् अलवे तया किं करवाणीति दिनद्वयम् अचिन्त्य मम जीवनस्य महत्वपूर्णः निर्णयः आसीत् तदनु धर्म सौहार्दं राष्ट्रीय हितासक्ति मनसि कृत्वा कार्यक्रम गमनस्य निर्णयं प्रकाश अयोध्या नागरिकाः मां स्वागत्य कुर्वन् सर्वे साधवः दार्शनिकाश्च माम् अवलोक्य अतुष्करं सामाजिकताध्ययने अस्माकं धर्मानुयायी एकः ममोपरि पत्रं प्रकटितवान् अस्ति मम नामधेयं दूरवाणीसङ्ख्यां च दत्त्वा सः सर्वे मुस्लिमान् बान्धवाः मां बहिष्कुर्युः आकारणम् अददात् मया क्षमा याचनीया इति सः सूचनां दत्तवान् अस्ति इति अवादि सचिवनियुक्ते विरोधः मालद्वीप चतुर्णां सचिवानां नियुक्ते अनुमतिं प्रदातुं विपक्षैः विरोधः व्यक्तीकृतः इति मालद्वीपसमुदायस्य संसदे प्रशासनस्य विपक्षाणां च साक्षिकाः संघर्षमभवत् एतस्मात् भानुवासरे विशेषं संसदः अधिवेशनाय भङ्गो जातः संसदाः परस्परं ताडनैः सह उत्पीठिकातः सांसदानां कण्ठपट्टिकां प्रगृह्य ताडनं कृतवन्तः तस्योपरि एकः पतित्वा मल्लयुद्धकरणदृश्यं सामाजिकान्तर्जाले प्रसरत् वर्तते श्रोतारग्रे वर्षत्रये भारतं विश्वस्य तृतीय आर्थिक शक्तिः नवदेहली अग्रिमे वर्षत्रये भारतस्य प्रगतिमूल्यं $5 कोटि प्राप्स्यति तेन भारतराष्ट्रं विश्वे एव तृतीयं बृहत् आर्थिकयुतं विराजते एवं 300-200 प्रमाणं $7 कोटि प्राप्स्यति इति केन्द्र वित्त सचिवालयः विश्वासं प्राकटयति एतत् साध्ये तृतीयस्थाने विद्यमानं जर्मनदेशं चतुर्थस्थाने विद्यमानं जपानदेशं च भारतं पृष्ठतः प्रेषयिष्यति 10 वर्षेभ्यः पूर्वं भारतम् आर्थिकशक्तौ 10वें स्थाने अवर्तत इदानीं भारतं 5मं स्थाने वर्तते कर्नाटक राज्यस्तर विद्वत् सम्मान कार्यक्रमः मैसूरु
कर्नाटक राज्यस्य सांस्कृतिकनगरम् इति ख्यातः मैसूरुनगरस्य वेदशास्त्रपोषिणी सभा गतेभ्यः 200-शतवर्षेभ्यः वेदशास्त्रागम छात्रेभ्यः भोजन प्रदान द्वारा वेदशास्त्रागमानां संरक्षणे महत्तमं पात्रम् आवहन्ति विराजते। प्रतिवर्षं वेदशास्त्र संरक्षकान् वेदशास्त्र संस्कृत विद्याः प्रसारयतः वेदशास्त्र विदुषः सम्मानानि अपि कुर्वन्ति। एषा सभा विद्वद्भ्यः वेदविद्यानिधिः इति विरुद्धं च प्रदाय प्रत्येकं विदुषे 35,000 रूप्यकं गौरवधनमपि दत्त्वा सम्माननानि कुर्वन्ति। संस्कृत भाषा प्रसारे अद्वितीय सेवां कृतवती विराजते। अन्नदानं, संस्कृत विद्या संरक्षणं, संस्कृत भाषा प्रसारिते त्रिविधानि कार्याणि वेदशास्त्र पोषणे सभा क्रियमाणा अस्ति। 24-द्विसहस्र वर्षस्य जनवरी मासस्य 31 दिनाङ्के बुधवासरे सायं 4:15 मैसूरु नगरस्य नादब्रह्म संगीत सभाङ्गणे 10 वेदशास्त्र विदुषां सम्मानन कार्यक्रमः समायोजितः अस्ति। विद्वद्भ्यः सम्मान प्रदाता श्री ए राम स्वामी महाभाग निवृत्त IAS अधिकारी कर्नाटक सर्वकार वेदशास्त्र पोषिणी सभायाः प्रोफेसर नागराज भट्ट सभाया अध्यक्ष स्थानम् अलंकरोत्। सभायाः गौरव कार्यदर्शी विद्वान A चंद्रशेखर अन्य कार्यकारिणी सदस्याः विद्वत् सम्मानेन कार्यक्रमं समागच्छन्तु इति सर्वान् विदुषा मैसूरु नागरिकान् सहृदयान् हितैषिणः जनान् स्वागतीकुर्वन्ति। तद्दिने वेदशास्त्र पोषणे सभायाः विद्वत् सम्माननानि स्वीकुर्वन्तः वेदशास्त्र विद्वांसः इति सन्ति। वेद विद्या निधे प्रशस्ति भाजः प्रथम ऋग्वेद विद्वान नागेश शास्त्री हेरलेकर बेलगावी, द्वितीय विद्वान S कृष्णमूर्ति भट्टः हुलिगारु सागर, कृष्ण यजुर्वेद अलंकार शास्त्र विद्वान पलतंक शंकर नारायण भट्टः पुत्तूरु कृष्ण यजुर्वेदीय विद्वान श्रीधर शेष अड्डे गोकर्ण अर्थवेद अथर्ववेद विद्वान। शास्त्र विद्या निधि प्रशस्ति भाजः पंचमः विद्वान डॉक्टर के राजगोपालाचार्य बेंगलुरु मैसूरु विश्वविद्यानिलयस्य स्नातकोत्तर संस्कृत संशोधना केन्द्रस्य निवृत्तः संस्कृत प्राध्यापकः प्राच्य विद्या संशोधनालयस्य निवृत्तः निर्देशकः अलंकार शास्त्र विद्वान। षष्ठमः प्रोफेसर TN प्रभाकरः तुरुवेकेरे साहित्य शास्त्र वेद विद्वान निवृत्त संस्कृत प्राध्यापक कर्नाटक सर्वकारस्य KLGA केंद्र निवृत्त अपर निर्देशक। सप्तम विद्वान G महाबलेश्वर भट्ट श्रृंगेरी व्याकरण अलंकार द्वैत वेदांत विद्वान निवृत्त अद्वैत वेदांत विद्वान निवृत्त व्याकरण शास्त्रज्ञ प्राध्यापक व्याकरण शास्त्र प्राध्यापक। अष्टमः विद्वान राजेश्वर शास्त्री जोशी धारवाड़ न्यायशास्त्र अद्वैत वेदांत शास्त्र विद्वान। नवमः डॉक्टर S रंगनाथ बेंगलुरु अद्वैत वेदांत साहित्य शास्त्र विद्वान निवृत्त संस्कृत प्राध्यापक। दशमः विदुषी दिनमणि श्रीनिवास मूर्ति मैसूरु धर्मशास्त्र अलंकार शास्त्र विदुषी भगवद गीता प्रसारिका शिक्षिका एते सर्वे 10 वेद शास्त्र संस्कृत विद्वांसः नैकेषु शास्त्रेषु निष्णाताः वेद मठाधिपतिभिः संघ संस्थाभिः सम्मानिताः राष्ट्र राज्य स्तर सम्मान भाजः उपयुक्त पुस्तक लेखकाः वेद शास्त्र संस्कृत विद्या प्रसारकाश्च वर्तन्ते। एते सर्वे अधुनापि वेदान् शास्त्राणि च संस्कृत भाषां च अध्येतुं समागच्छद्भ्यः छात्रेभ्यः विद्यादानानि कुर्वन्तः सार्थक महोपकाराः त्यागजीवनानि यापयन्तः विराजमानाः सन्ति।
एतेषां दशविदुषां वेदशास्त्र संस्कृत बोधन प्रसार सेव कार्याणि संवीक्ष्य मैसूरु वेदशास्त्र पोषणे सभा अस्मिन् शुभदिने समुचित विरुद्धानि प्रशस्ति फलकानि राङ्कौष्णीष पुष्पफलानि पञ्चत्रिंशत् सहस्र गौरव धनं च दत्त्वा सम्मानयति। सर्वे संस्कृत विद्वांसः संस्कृताभिमानिनः समारोहम् आगत्य कार्यक्रमं यशस्विनं कुरुत इति वेदशास्त्र पोषणे सभायाः हृदयपूर्वकम् आह्वानम् अस्ति। सर्वे समागच्छन्तु इति तु हृदयपूर्वक प्रार्थना च। श्रोतारादितनीय वार्तात्रय समाप्यते। मिलामः पुनः भिन्न वार्ता विशेषः। तावत् मङ्गलं भवतु। जयतु संस्कृतं जयतु।